वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूप शिपिविष्टप्रकाशनः। ओजस्तेजो द्युतिधर प्रकाशात्मा प्रतापनः। वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः। अमृतांशुर्भवो भानुः शशबिन्दुः सुरेश्वरः। औषधं जगतस्येतु सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथः पवनः पावनो नरः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। युगादिगुरावर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रयुगन्तयुध। इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युतप्रथितः प्राणः प्राणदो वासवानुजः। अपान्विधिरधिष्ठानमप्रमत्तप्रतिष्ठितः। स्कन्दः स्कन्दधरो धूर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानो रादिदेवः पुरन्दरः। अशोकस्था